अस्तु, आरब्धम्। इदानीम् अस्माकं विषयः अस्ति एकनवतितमा कारिका। एकनवतितमा कारिका अस्ति इदानीम् अस्माकम् अद्यतनचर्चायाः विषयः। अस्माकं वर्गे वर्गान्तकाले मया उक्तम् एकः विषयः उपस्थापितः ह्यः। सः एवम् एषः विषयः आसीत्, यदा वयं दूरात् वा अन्धकारे वा दूरे वृक्षं दृष्ट्वा गज इव भासते इति उक्तम्, अथवा रज्जुं दृष्ट्वा अन्धकारे सर्प इव भासः भवति इति उक्तम्। दूरे यः वृक्षः दृश्यते तं दृष्ट्वा गज इत्येव बोधः भवेत् इति नास्ति। गज इत्यपि भवितुमर्हति, पर्वतम् इत्यपि भवितुमर्हति, किञ्चित् दूरे अस्ति चेत् मेघः इत्यपि भवितुमर्हति। तर्हि एवं नियमः नास्ति, तेन गजरूपेण एव भवितव्यम् इति तु नास्ति। तथा एकः निश्चितक्रमः नास्ति तत्र। अत्रापि भासः एव अस्ति, ध्वनिः भासते इति भवन्तः उक्तवन्तः, परन्तु अत्र भासे कश्चन क्रमः अस्ति। वर्णः, पदं, वाक्यम् इति कश्चन नियतः क्रमः तत्र अस्ति। तस्य कारणं किम् इति प्रश्नः। शब्दावबोधकाले, ध्वनिश्रवणकाले वर्ण, पद, वाक्यबोधः भवति। कश्चन नियतः क्रमः तत्र अस्ति। तस्य किं कारणम् इति विषयः चर्चायाः। एतस्य समाधानम्, एतस्य उत्तरं केनचित् उदाहरणेन आचार्यः अग्रिमायां कारिकायां प्रतिपादयितुम् आरभते। तर्हि तत्र वयं पश्यामः तत्र किं वदति आचार्यः। कारिकां पठित्वा अग्रे गच्छामः। तत्र एवमस्ति कारिका, पठामः। यथानुपूर्वी नियमो विकारे क्षीरबीजयोः तथैव प्रतिपत्ॄणाम् नियतो बुद्धिषु क्रमः पुनरेकवारं। यथानुपूर्वी नियमो विकारे क्षीरबीजयोः तथैव प्रतिपत्रूणाम् नियतो बुद्धिषु क्रमः एवमस्ति। तत्र पदच्छेदं
विकारे क्षीरबीजयोः तथैव प्रतिपत्तॄणां नियतो बुद्धिषु क्रमः इति अस्ति। यथा आनुपूर्वी नियमः विकारे क्षीरबीजो तथैव प्रतिपत्तॄणां नियतो बुद्धिषु क्रमः इति पदच्छेदः। तत्र किमस्ति? यथा एकं लौकिकम् उदाहरणं तत्र उपस्थापयति। यथा क्षीरबीजयोः, पश्यतु, क्षीरविषये आचार्यः प्रतिपादयति, क्षीरविषये बीजविषये च प्रतिपादयति। क्षीरविषयः एतदर्थम् उपस्थापयति, दुग्धात् वयं घृतं कुर्मः, दुग्धात् घृतं निष्कासयामः। दुग्धात् घृतनिष्कासने दुग्धे घृतमस्ति, घृतस्य निष्कासनं भवति, परन्तु दुग्धात् घृतनिष्कासनकाले तत्र कश्चन क्रमः अस्ति। प्रथमं तु दुग्धम् उष्णीकर्तव्यं भवति, तदनन्तरं तत्र आतञ्चनं स्थापनीयं भवति, तत् दधि आतञ्चनरूपेण तत्र स्थापयति, तर्हि दुग्धं दधि भवति, तस्य पुनः आलोढनं मथनं करोति, मथनोत्तरकाले ततः नवनीतं जायते, नवनीतं पुनः उष्णं करोति चेत् घृतं भवति। तर्हि दुग्धात् घृतं भवति इत्यत्र कश्चन क्रमः तु अस्ति एव, 1 by 1 भवति, एकोत्तरम् अपरं कार्यम् इति भवति। बीजविषये अपि एवमस्ति। तत्र एक बीजं स्थापयति, बीजः तु वृक्षरूपेण परिवर्तते, परन्तु तत्रापि क्रमः अस्ति। तत्र प्रथमं बीजं स्थापयामः, तदनन्तरम् अङ्कुरः जायते, तद् क्रमेण वर्धते, तद् एवं शाखोपशाखारूपेण वृक्षरूपेण परिवर्तितः भवति। तत्रापि कश्चन क्रमः अस्ति। तं क्रमं मनसि निधाय आचार्यः वदति क्षीरबीजयोः इति। क्षीरबीजयोः इति कथनस्य आशयः सः। तत्र तदेव वदति आचार्यः, यथा क्षीरबीजयोः विकारे च आनुपूर्वी नियमः दृश्यते। दृश्यते इति अत्र नास्ति, दृश्यते इति अस्माभिः योजनीयम्। यथा क्षीरबीजयोः विकारे च इत्यपि योजनीयम्। यथा क्षीरबीजयोः विकारे आनुपूर्वी नियमः दृश्यते। आनुपूर्वी नियमः इत्युक्ते नियतः कश्चन क्रमः इत्यर्थः। नियतक्रमः, निश्चितः कश्चन क्रमः तत्र अस्ति इति दृश्यते। तत्तु वयं द्रष्टुं शक्नुमः, अस्माकम् अनुभवे भवति। तथैव एवमेव एव प्रकारेण प्रतिपत्तॄणाम् इति अस्ति अत्र श्लोके। प्रतिपत्तॄणाम् इत्यस्य अत्र वाक्यप्रतिपत्तॄणाम् इति अस्माभिः योजनीयं। कस्य प्रतिपत्ता अस्ति? प्रतिपत्ता इति बोधा, वाक्यग्रहीता। प्रतिपत्ता इति ग्रहीता। कस्य ग्रहणं करोति? वाक्यस्य ग्रहीता। तेन कारणेन तथैव इत्यनन्तरं वाक्य इति एकं पदं, वाक्य इति एकं पदं योजयामः। तेन तथैव वाक्यप्रतिपत्तॄणाम्
इत्युक्ते वाक्यगृहीतॄणां बुद्धिषु बुद्धौ बुद्धिषु तेषां बुद्धौ क्रमः नियतः वर्तते। क्रमः नियतः वर्तते इत्युक्ते वर्णः पदं वाक्यम् इति कश्चन क्रमः नियतरूपेण वर्तते इत्यर्थः। यदा यदा पूर्वोक्त दृष्टान्तानुसारं वाक्यप्रतिपत्तॄणामपि बुद्धिषु कश्चन क्रमः नियतः वर्तते, तद् आदितः एव नियतः वर्तते। यथा दुग्धात् घृतस्वीकरणाय घृतलाभाय कश्चन क्रमः पूर्वं मया प्रतिपादितः। दुग्ध उष्णीकरणादारभ्य नवनीत उष्णीकरणपर्यन्तं यः क्रमः, तेन क्रमेणैव तत्सर्वं भवति। एवमेव वृक्षात् बीजात् वृक्षोत्पत्तिरपि एवमेवं भवति। वृक्षात् बीजोत्पत्तिरपि एवमेवं भवति। तत्रापि बीजवपनानन्तरम् अंकुरः जायते, अंकुरोत्तरं मन्तं मन्तं लघु सस्यरूपेण परिवर्तते, तदनन्तरं सः शाखोपशाखारूपेण वृक्षरूपेण परिवर्तते इति क्रमः। महावृक्षरूपेण परिवर्तते। तर्हि महावृक्षः एकस्मात् बीजात् जायते। महावृक्षः एकस्मात् बीजात् जायते। तत्र क्षीरबीजयोः विषये एतादृशः कश्चन क्रमः यथा दृश्यते, तद्वत् वाक्यविषये अपि, वाक्यावगमनविषये अपि, वाक्यबोधविषये अपि वर्ण पद इत्यादि कश्चन क्रमः तत्र निश्चितः अस्ति। स्वाभाविकरूपेण तत्र निश्चितः अस्ति इति एतस्याः कारिकायाः आशयः। अत्यन्त सरलकारिका अस्ति, अर्थः स्पष्टः, अत्र कोऽपि गूढार्थः वा किमपि नास्ति। पदार्थानां नियतशक्तित्वात् यथा क्षीरबीजयोः विकारे दधि वृक्षभावेन परिणामे आनुपूर्वी नियमः क्रमनियमः, अहं तत्र विवरणं पठन् अस्मि, तथैव प्रतिपत्तॄणाम् अर्वादृशाम् अस्मदादीनां स्फोटविषयासु बुद्धिषु पूर्णं वर्णविषया, ततः पदविषया, ततः वाक्यविषया बुद्धिरिति क्रमः नियतः वर्तते। नियतक्रमत्वात् व्यञ्जकस्य व्यङ्ग्यस्यापि क्रमनियमः इत्यर्थः। अयं क्रमः बुद्धौ वर्तते व्यञ्जकस्य। नियतक्रमः तत्र व्यञ्जकस्य ध्वनेः अस्माकं मनसि वर्तते, बुद्धौ वर्तते। तद् व्यङ्ग्यस्यापि क्रमनियम इव भासते इत्यर्थः इति तस्य आशयः। तावदेव तत्र तस्मिन् विषये वक्तव्यमस्ति। तस्य अधिकविवरणस्य तत्र किमपि तथा न दृश्यते। एकवारम् अन्वयं पश्यामः। यथा क्षीरबीजयोः विकारे च आनुपूर्वी नियमः दृश्यते, तथैव वाक्यप्रतिपत्तॄणां बुद्धिषु क्रमः नियतः वर्तते। वर्तते इति अस्माभिः तत्र योजनीयमस्ति। वर्तते इति तत्र नास्ति, वर्तते इति अस्माभिः योजनीयम्। एवं तर्हि पूर्वं तस्य पूर्णम् अन्वयक्रमः भवति। यथा क्षीरबीजयोः विकारे च आनुपूर्वी नियमः दृश्यते, तथैव वाक्यप्रतिपत्तॄणां बुद्धिषु क्रमः नियतः वर्तते इति कारिकायाः अन्वयः। तावदेव तस्मिन् विषये वक्तव्यमस्ति। एकवारं पठित्वा अग्रिमां कारिकां प्रति गच्छामः।
यथानुपूर्वी नियमो यथानुपूर्वी नियमो विकारे क्षीरबीजयोः विकारे क्षीरबीजयोः तथैव प्रतिपत्तॄणां प्रतिपत्तॄणां नियतो बुद्धिषु क्रमः। नियतो बुद्धिषु क्रमः। अग्रिमा कारिका। एतस्मिन् प्रकरणे द्विनवतितमपर्यन्तम् अयं विषयः चलति, 29तमकारिकापर्यन्तं। तर्हि अस्मिन् प्रकरणे तत्र एषा अन्तिमा कारिका। तत्र विषयः अस्ति, तत्र मीमांसकमतम् उपस्थापयति अस्मिन् विषये। वर्णनित्यत्ववादिनः मीमांसकाः, तद् वयं पूर्वमपि पठितवन्तः, पूर्वमपि दृष्टवन्तः। वर्णनित्यत्ववादिनः भवन्ति ते मीमांसकाः। तेषां मते वर्णात् भिन्न पदं वा वाक्यं वा नास्ति। वर्णात् भिन्नं किं? वर्णात् भिन्नं पदं वा वाक्यं वा तेषां मते नास्ति। एक निश्चितक्रमेण कश्चन निश्चितक्रमः, तेन क्रमेण वर्णानाम् अभिव्यक्तिः भवति, पदं वाक्यं च। वर्णानां विशेषणं, वर्णानां विन्यासः विशेषक्रमेण वर्णानां विन्यासः भवति, तत् पदरूपेण वाक्यरूपेण दृश्यते। वर्णः इति सत्यं। वर्णाद् भिन्नं पदं वा वाक्यं वा। पदवाक्यादीनां एषः भागभेदः, अर्थात् पदरूपेण वाक्यरूपेण यः भागभेदः भवति, तत् केवलं बोधाय उपकारकं भवति। पदवाक्य इत्यादि भागभेदः, तत्र भागभेदः सर्वे वर्णाः, परन्तु पदरूपेण यः भागः अथवा वाक्यरूपेण यः भागः इति दृश्यते, तत् केवलं कस्य कृते भवति इति उक्तं? तत् केवलं अवबोधाय उपकारकं भवति इत्यर्थः। वस्तुतः वर्णः एव सत्यमस्ति, वर्णः एव नित्यमस्ति। पदं वा वाक्यं वा तथा नास्ति, तत् केवलम् उपकारकम् इति वर्णनित्यवादिनां मीमांसकानां मतम्। मीमांसकाः वर्णनित्यवादिनः, तेषां मतमेतत्। तर्हि तत्र अग्रिमा कारिका, तस्मिन् विषये अग्रिमा कारिका पठामः। भागवत्स्वपि तेष्वेव रूपभेदो ध्वने क्रमात् निर्भागेष्वभ्युपायो वा भागभेद प्रकल्पनम्। पुनरेकवारं। भागवत्स्वपि तेष्वेव रूपभेदो ध्वने क्रमात्
निर्भागेष्वभ्युपायो वा निर्भागेष्वभ्युपायो वा भागभेदप्रकल्पनम् भागभेदप्रकल्पनम्। भागवत्सु अपि तेषु एव रूपभेदः ध्वनेः क्रमात् निर्भागेषु अभ्युपायो वा भागभेदप्रकल्पनम् इति अस्ति। भागवत्सु अपि तेषु एव रूपभेदः ध्वनेः क्रमात् निर्भागेषु अभ्युपायः वा भागभेदप्रकल्पनम् इति पदच्छेदः। भागवत्सु अपि तेषु अर्थात भागवत इत्युक्ते भागवत समुदित वर्णरूपेषु इत्यर्थः। तेषु अर्थात सखंड पदवाक्येषु भागवत्सु अपि तेषु इत्युक्ते अवयव सहित पदवाक्येषु इत्यर्थः। सखंड पदवाक्येषु भागवत्सु अपि तेषु ध्वनेः क्रम एव ध्वनेः क्रमात् एव कस्य ध्वनेः इति योजनीयम्। उच्चरित इति शब्दः योजनीयः तत्र। इत्युक्ते भागवत्स्वपि तेषु उच्चरित ध्वनेः क्रमादेव उच्चरित ध्वनेः क्रमादेव इति अन्वयः करणीयः। अर्थात् भागवत्स्वपि तेषु सावयव पदवाक्येषु अवयव सहित पदवाक्येषु उच्चरित ध्वनेः क्रमादेव ध्वनेः वयम् उच्चारणं कुर्मः तेन उच्चारित ध्वनेः क्रमात् अत्र यः क्रमः अस्ति तस्य आधारेण रूपभेदः उक्तः। रूपभेदः भवति। कथं रूपभेदः भवति यदा वयं पश्यामः। नकारः अस्ति, नदी इति शब्दः अस्ति। तत्र नकारोत्तर दकारोत्तर इकारः इति एकः क्रमः। एतदेव दीन इति वयं कुर्मः। वर्णः सत्यं समानः परन्तु अर्थः भिन्नः जातः। नदी इत्यस्य भिन्नः अर्थः, दीनः इत्यस्य भिन्नः अर्थः। न इति तत्रापि अस्ति, दी इत्यपि अस्ति, उभयत्रापि नकारापि अस्ति। नदी अर्थः भिन्नः, दीन इत्यस्य अर्थः भिन्नः भवति। तत्र कश्चन क्रमः, तेन क्रमेण वस्तुतः अर्थबोधः भवति। तत्र किं करणीयं भवति, क्रमादेव रूपभेदः उक्तः। तर्हि रूपभेदः उक्तः इत्यस्य पूर्वं नदी दीनादिषु रूपभेदः उक्तः इति अस्माभिः योजनीयं। तर्हि पूर्णान्वयः भवति। रूपभेदः इति शब्दात् पूर्वं किं योजयामः, नदी दीनादिषु रूपभेदः उक्तः। रूपभेदः उक्तः। तत्र पश्यतु, इदानीं तावत्पर्यन्तम् अन्वयः जातः। भागवत्स्वपि तेषु इत्युक्ते सावयव अथवा अवयव सहित पदवाक्येषु, अर्थात् पदमिति अवयवः, वाक्यमिति तत् अवयव सहित पदवाक्येषु उच्चारित ध्वनेः क्रमादेव
नदी दीनादिषु रूपभेदः उक्तः। रूपभेदः उक्तः उक्तः इति अस्माभिः योजनीयं। तत्र रूपभेदः उक्तः। तत्र पश्यतु, इति एक स्टेट्मेंट अस्ति। अर्थात् कश्चन क्रमः, कस्य क्रमः? वर्णानां क्रमः। वर्णानां क्रमेण तत्र रूपभेदः उक्तः अस्ति। निर्भागेषु पक्षेषु, इदानीं द्वितीयः पक्षः, निर्भागेषु पक्षेषु, निर्भागेषु इत्युक्ते निर्भागेषु पक्षेषु अखण्डम् अस्ति पदवाक्यम्, अखण्डमस्ति पदवाक्यम् इति पक्षे तु निर्भागेषु, तत्र निर्भागः इत्युक्ते कोऽपि पदवाक्य इत्यादि भेदः नास्ति। निर्भागः पूर्वं तु पदम् इत्यादि भेदसहितं यदि वयं चिन्तयामः, तत्र यः भेदः दृश्यते तस्य रूपभेदस्य कारणं ध्वनेः क्रमात् इति। निर्भागपक्षे तु तर्हि नित्यमस्ति वर्णः इति ये मीमांसकाः अर्थं कुर्वन्ति, सिद्धान्तं कुर्वन्ति, तेषां कालेन वा देशेन वा कोऽपि व्यवायः नास्ति। तत्र पूर्वं परम् इति भावभेदः अपि तस्य नास्ति। परन्तु वर्णानां नियतक्रमेण एकः समूहः भवति, तेन पदवाक्यप्रतीतिः भवति इति प्रथमपक्षस्य आशयः। इत्युक्ते वर्णानां नियतः कश्चन क्रमः, यदा नकारोत्तर दी इति वदति चेत् नदी क्रमः, दी उत्तर न वदति चेत् अपरः कश्चन क्रमः, तेन एवं भवति। वर्णानां वस्तुतः क्रमः नास्ति, वर्णानां कोऽपि क्रमः नास्ति। वर्णानाम् अभिव्यञ्जनं ध्वनिना क्रियते। वर्णानाम् अभिव्यञ्जनं कथं भवति? वर्णानाम् अभिव्यञ्जनं ध्वनिना भवति। ध्वनिना वर्णानाम् अभिव्यञ्जनं, तस्य ध्वनेः क्रमः अस्ति। न इति पूर्वमस्ति, न इति पहार, यदा वृक्षः इत्यादि भिन्नभिन्नशब्दाः, कूपः, यूपः, तत्र वर्णानां क्रमः नास्ति, वर्णाः एवं सन्ति, ध्वनेः क्रमः भवति। यदा भवन्तः ध्वनेः उच्चारणकाले, ध्वनि अभिव्यञ्जनकाले तत्र कश्चन क्रमः भवति। तेन सूपः, यूपः, पश्यतु, तत्र सूपः इति एकवारम् उक्तं, तदनन्तरं सु इति निष्कास्य तत्र यु इति स्थापयति चेत् अर्थः भिन्नः, यूपः इति भिन्नः जातः। जरा इति शब्दः, तद् पीडितं करोति चेत् राजा भवति, जरा इति शब्दः राजा इति भवति। तत्र सर्वत्र वर्णानां कः भेदः अस्ति? जरा इत्यत्र यः रा इति अस्ति, स एव राजा इत्यत्रापि अस्ति, परन्तु अर्थे भेदः अस्ति। किमर्थम् अर्थे भेदः भवति? तत्र ध्वनेः क्रमः भिन्नः, तत्र क्रमानुसारं तस्य परिवर्तनं भवति। वर्णानां भेदः नास्ति, वर्णानां भेदः नास्ति। एतद् वस्तुतः यद् भिन्नम् इति दृश्यते तद् वस्तुतः ध्वनेः भेदः इति वर्णस्फोटवादिनां मतं। मीमांसकाः वर्णस्फोटवादिनः, तेषां मीमांसकानां मतम् एवमस्ति। अर्थात् तत्र वर्णः एव मुख्यं, तदेव सत्यं, तत्र कोऽपि भेदः नास्ति। यः भेदः दृश्यते
तत्तु ध्वनेः भेदः, ध्वनिभेदेन तत्र भेदः इव दृश्यते इति केषां मतं? मीमांसकानां मतं। कीदृशानाम्? अखण्डस्फोटवादिनां मीमांसकानां मतमस्ति एतत्। इति एकः भागः। परन्तु अखण्डपदवाक्यस्फोटवादिनः अपि सन्ति। पक्षे द्वितीयपङ्क्ति तदेव निर्भागेषु अभ्युपायः इति। निर्भागेषु पक्षेषु अर्थात् तत्र अखण्डमस्ति, पदवाक्ये अखण्डता अस्ति, पूर्वं तु सावयवत्वं कथितं, न तथा नास्ति। अखण्डमस्ति इति यः पक्षः भवति तत्र भागभेदप्रकल्पनं, यदा वयं पूर्वमेव उक्तवन्तः, अखण्डवाक्यस्फोटवादिनः वैयाकरणाः, तदहं ह्यः अपि उक्तवान्। अखण्डवाक्यस्फोटवादिनः, मीमांसकाः तु वर्णस्फोटवादिनः। उभयोरपि शब्दनित्यता तु अस्ति एव। वैयाकरणानामपि वैयाकरणाः अपि शब्दनित्यत्ववादिनः, मीमांसकाः अपि शब्दनित्यत्ववादिनः। मीमांसकानां तु वर्णस्फोटनित्यत्वम् अस्ति, वैयाकरणानां तु अखण्डवाक्यस्फोटत्वम् अस्ति इति भेदः। तेषां पक्षे निर्भागपक्षे इत्युक्ते अखण्डवाक्यस्फोटपक्षे भागभेदप्रकल्पनं। भागभेदप्रकल्पनं नाम वर्णं पदम् इत्यादि भागभेदप्रकल्पनं कल्पना। अखण्डबोधे, बोधे अखण्डबोधे तन्नास्ति तत्र, तदस्माभिः योजनीयम्। इदानीम् अहं पुनरेकवारं द्वितीयपङ्क्तेः अन्वयक्रमं वदामि। निर्भागेषु पक्षेषु, पक्षेषु इति कंसे, भागभेदप्रकल्पनं, भागभेदप्रकल्पनं, तदनन्तरम् अखण्डबोधे इति योजनीयम्। अखण्डबोधे अभ्युपायो वा, अभ्युपायो वा भवेत् इति क्रियापदं योजयामः। क्रियापदं नास्ति, क्रियापदं योजयामः। अभ्युपायो वा इत्युक्ते निर्भागेषु पक्षेषु इत्युक्ते अखण्ड वाक्यस्फोटवादिनां पक्षे भागभेदप्रकल्पनं, यः भागभेदः वर्णं, वर्णः, पदम् इति भागभेदः भवति खलु, सः अखण्डवाक्यस्फोटे, अखण्डबोधे, अखण्डपदवाक्यबोधाय अभ्युपायः भवति। अभ्युपायः भवति, अभ्युपायः नाम उपायः भवति। अखण्डवाक्यस्फोटनिमित्तम्, अखण्डवाक्यस्फोट अवगमनाय, अखण्डवाक्यस्फोट निमित्तं किं वर्णः इत्यादि किमस्ति? अभ्युपायः अस्ति, उपायः अस्ति। सः कमस्ति? निर्भागेषु भागभेदप्रकल्पनम् उपायः इति। यथा सखण्डपदवाक्यस्फोटवादिनां पूर्वपूर्ववर्णानां सखण्डपदादिबोधे उपायता, तथा निर्भागेषु अखण्डपदादिस्फोटेषु भागभेदप्रकल्पनम् उपायः। तत्र पूर्वोक्त उपायः रूपभेदः उक्तः, आचार्यः अनया कारिकया अत्र उपस्थाप्य अयं विषयः अत्र समाप्तः भवति। तत्र किं किम् उक्तं? भागवत्स्वपि तेषु उच्चार्यः ध्वनेः क्रमात् एव नदी दीनादिषु रूपभेदः उक्तः। निर्भागेषु पक्षेषु भागभेदप्रकल्पनम् अखण्डबोधे अभ्युपायः वा
भवेत् अभ्युपायः वा भवेत् इति तत्र कार्यायः तत्र सामान्य अन्वयः। इदानीम् अहं चिन्तयामि अवगतमिति, तर्हि वयम् अग्रे गन्तुं शक्नुमः। यदि कोऽपि संशयः अस्ति प्रष्टुं शक्नुवन्ति, अन्यथा वयम् अग्रे गच्छामः। इदानीम् एतदेकं प्रकरणम् अत्र समाप्तम्। अग्रे गच्छामः। पठामः। भागवत्स्वपितेष्वेव भागवत्सु पितेषु एव रूपभेदो ध्वने क्रमात् रूपभेदो ध्वने क्रमात् निर्भागेष्वभ्युपायो वा निर्भागेष्वप्युपायो वा भागभेदप्रकल्पनम् भागभेदप्रकल्पनम्। अस्तु, इदानीं वयम् अग्रे गच्छामः। द्विनवतिकारिका इदानीम् अत्र समाप्ता। अग्रिमा कारिका तत्र 93 चतुर्नवति इति कारिकाद्वयं तत्र स्फोटभेदानां विषये किञ्चित् ईषत् प्रतिपादयति। तदनन्तरम् अग्रे पुनः विस्तृतमस्ति। तत्र जातिस्फोटः व्यक्तिस्फोटः इति विषयद्वयम् अत्र प्रतिपादयति। 93 चतुर्नवति इति कारिकाद्वयम् तत्र जातिस्फोटविवरणमपि करोति, व्यक्तिस्फोटविवरणमपि करोति। तत्र जातिस्फोटः इत्यपि अस्ति, व्यक्तिस्फोटः इत्यपि अस्ति। तत्र तस्मिन् विषये अग्रे तस्य प्रतिपादनम्। तत्र जातिस्फोटवादिनाम् इत्युक्ते अखण्ड शब्दगत जाति, अर्थात् शब्दे यः जाति भवति तद् अखण्डः अस्ति। अखण्ड शब्दगत जातिं ये स्वीकुर्वन्ति तादृशानां जातिस्फोटवादिनां तत्र मतम् अवतारयति आचार्यः अध्यात्मिकायाम्। अखण्डस्फोटेषु शब्दानित्यत्वम् अभ्युगम्य अखण्डायाः शब्दगतजातेः वा अशब्दगतेः अचत्वम् अभ्युपगच्छतां जातिस्फोटवादिनां मतः। अर्थात् ये जनाः अखण्ड शब्दगत जातिं वाचकरूपेण स्वीकुर्वन्ति तेषां जातिस्फोटवादिनां मतम् अत्र उपस्थापयति। तत्र तदनन्तरं पुनः 93 चतुर्नवति मध्ये वयं गच्छामः चेत् तत्र शब्दतत्त्वम् इति विषयः तत्र भिन्नं तत्र प्रतिपादयति। इति तत्र अत्र जातिस्फोटः भवति, तत्र अखण्ड एतद् भवति। पश्यामः, वयं पठामः इदानीम्। अनेकव्यक्त्यभिव्यङ्ग्या जातिस्फोट इति स्मृता कश्चिद्व्यक्तय एवास्य ध्वनित्वेन प्रकल्पिता। अनेकव्यक्त्यभिव्यङ्ग्या जातिस्फोट इति स्मृता कश्चिद्व्यक्तय एवास्य
कश्चिद् व्यक्तिरेवास्य ध्वनित्वेन प्रकल्पिता। ध्वनित्वेन प्रकल्पिता। प्रकल्पिता। पदच्छेदं कुर्मः। अनेकव्यक्त्यभिव्यङ्ग्याः जातिः स्फोटः इति स्मृतः। अनेकव्यक्त्यभिव्यङ्ग्या जातिः स्फोट इति स्मृतः। भवन्तः जानन्ति तत्र जाति अनन्तरं व्यक्ति इति पक्षद्वयम्। जाति इत्युक्ते धर्मः। यदा गौः इति व्यक्ति, गोत्वम् इति जाति। एतत् सामान्य सिद्धान्तः। व्यक्तौ वर्तमानः धर्मः जातिः। गौः इति व्यक्ति, तस्मिन् वर्तमानः धर्मः गोत्वम्। नीलः वर्णः नीलत्वं तस्य जाति। मनुष्यः मनुष्यत्वम्। एवम् अस्ति। अनेकव्यक्त्यभिव्यङ्ग्यः जातिः स्फोटः इति स्मृता। जातिः स्फोट इति स्मृता इति उक्तम्। कैचित् व्यक्तयः एव अस्याः ध्वनित्वेन प्रकल्पिता इति द्वितीयपङ्क्ति। कश्चित् व्यक्तयः एव अस्याः ध्वनित्वेन प्रकल्पिता इति। तत्र नित्यत्ववादिनः पक्षः। कश्चित् कश्चित् इति आकृतिनित्यत्वात्। कश्चित् आकृतिनित्यत्ववादिनः तेषाम् आकृति इति जाति। आकृति इति जाति। आकृति तथा भाष्ये साङ्ख्ये आकृतिशब्दः प्रयुक्तः अस्ति। आकृति इति जातिः इत्यर्थः। तत्र कश्चित् कश्चित् इत्युक्ते नित्यत्ववादिभिः इत्यर्थः। शब्दगता जातिः नित्या इति कारणेन शब्दगता जाति अर्थात एकैकस्मिन् तत्र शब्दे या जातिः वर्तते सा जाति नित्या अस्ति। जाति नित्या अस्ति इति कृत्वा शब्दः नित्यः इति तेषां मतम्। एकः भिन्नप्रकारः। तत्र कथं ते स्वीकुर्वन्ति? शब्दगतजातिः नित्या। तदेव जातिः च धर्मः। सः धर्मः नित्यः। कारणेन सः धर्मः नित्यः इति कृत्वा तेन कारणेन शब्दः नित्यः इति तेषां न्यायः, सिद्धान्तः। तदेव तादृशानां शब्दनित्यत्व तत्र ते अस्ति नित्यत्ववादिनः। तेषां पक्षे कैश्चित् नित्यत्ववादिभिः एवं स्मृताः, एवं सिद्धान्तितवन्तः। स्मृताः इति ते एवं कथितवन्तः, एवं चिन्तितवन्तः। कथम्? अनेकव्यक्त्यभिव्यङ्ग्या, अनेक शब्दव्यक्तिभिः अनेकव्यक्त्यभिव्यङ्ग्या इति उक्तम्। अनेकव्यक्त्यभिव्यङ्ग्या इत्युक्ते अनेक शब्दव्यक्तिभिः अभिव्यङ्ग्या जातिः। अनेक व्यक्ति द्वारा अभिव्यङ्ग्या भवति जाति। का जाति? शब्दजाति। शब्दस्य जाति। शब्दजातिः स्फोट इति स्मृताः। तस्य स्फोट इति तेषां विवरणम्। स्फोटः इति तेषां पक्षे अनेक
शब्दव्यक्तिभिः अभिव्यङ्ग्या अभिव्यक्ता शब्दजातिः स्फोट इति स्मृताः। तत्र एवमस्ति, स्फोटः प्राथमिकरूपेण द्विविधः, जातिस्फोटः व्यक्तिस्फोटः च। प्राथमिक विभागं करोमि, तदनन्तरं पुनः पद वर्ण तत्र वर्ण पद वर्णजातिस्फोटः, पदजातिस्फोटः, वाक्यजातिस्फोट इत्यादि भिन्न भिन्न प्रकाराः भवन्ति, स्फोटप्रकाराः भवन्ति। तदनन्तरं वयं चिन्तयामः। प्राथमिकरूपेण बेसिकली एकः जातिस्फोटः, अपरः व्यक्तिस्फोटः। यदि व्यक्तिस्फोटे वर्ण पद वाक्य व्यक्तिस्फोटाः भवन्ति, एवमेव जातिस्फोटे वर्ण पद वाक्य जातिस्फोटः भवति। तत्र एतेषां मते, जातिस्फोटवादिनां मते उच्चारितध्वनिना शब्दगत जातिम् अभिव्यञ्जयति। उच्चारितेन ध्वनिना किम् अभिव्यञ्जयति? शब्दगत जातिम् अभिव्यञ्जयति। इत्युक्ते कश्चन घटः इति उच्चार्यते, केनचित् घटः इति उच्चार्यते, कोऽपि उक्तः घटः इति। तत्र किं बुद्धं भवति, तत्र किम् अवगतं भवति? घटशब्दस्य उच्चारणेन घटत्वं बुध्यते इति तेषां मतं। कश्चन घटः इति उच्चारितः, घटशब्दस्य उच्चारणेन घटजातो वर्तमानस्य घटस्य बोधः भवति, अर्थात् घटत्वस्य बोधः भवति। तद् घटत्वम् इति जाति, तस्य बोधः भवति। अनन्तरं सा जातिः नित्या अस्ति, कारण घटः नष्टः भवति चेदपि घटत्वं नष्टं न भवति। तद् यत्र घटत्वमिति नित्यमस्ति। यदा भवतां हस्ते गृहे एकः घटः अस्ति, सः घटः छिन्नः जातः, भग्नः जातः, घटव्यक्ति भग्नः जातः, परन्तु घटत्वं नाम तस्य धर्मः अस्ति खलु, तत्तु नष्टः न भवति, तत्तु चिरं तिष्ठति। यदा गौ नश्यति कदाचित्, परन्तु गोत्वं तिष्ठति, गोत्वं भवति। तेन कारणेन जाति नित्या अस्ति तेषां पक्षे। सा नित्या जातिः स्फोट इत्युच्यते। तेषां पक्षे स्फोटस्य विवरणं नाम सा जाति। सा जाति कीदृशी जाति? अनेक व्यक्त्यभिव्यङ्ग्या जाति। अनेक व्यक्त्यभिव्यङ्ग्या, अनेक व्यक्त्यभिव्यङ्ग्या इत्युक्ते अनेक वर्ण पदादिभिः अभिव्यक्ता जातिः किमुच्यते? स्फोट इत्युच्यते इति तेषां मतं। तदेव अनेक तत् घटः इत्युच्चारिते सति घटत्वस्य बोधः भवति इति। जातिः नित्या, जातिः नित्या, जातिः नित्या अस्ति इति कारणेन शब्द जाति इति शब्दः अपि नित्यः। जातिः नित्या अस्ति लोके, जाति नित्या अस्ति इति कृत्वा शब्द जातिरपि नित्या अस्ति इति तेषां सिद्धान्तः। तदेव अनेक व्यक्ति अभिव्यङ्ग्या जाति स्फोट इति स्मृता इति वदति। अस्याः जातेः द्वितीया उक्ति। अस्याः जातेः शब्दरूपव्यक्तयः, तत्र शब्दरूप इति नास्ति, अस्याः जातेः व्यक्तयः इति अस्ति। कीदृशः व्यक्तयः? शब्दरूपव्यक्तयः इति अस्माभिः स्वीकरणीयम्। कारणं जातेः तत्र
व्यक्तयः प्रकाशकाः के भवन्ति? शब्दरूप व्यक्तयः। जाति अवबोधनाय जाति व्यञ्जनाय किम् आवश्यकं भवति? शब्दरूपः अपेक्षितः भवति। तत्र अस्याः जातेः शब्दरूप व्यक्तयः कथं भवति? ध्वनित्वेन प्रकल्पिताः, ध्वनि इति रूपेण प्रकल्पिताः वर्तन्ते इति तस्य अन्वयः। अस्याः जातेः अर्थात् पूर्वोक्त जातेः अनेक व्यक्त्यभिव्यङ्ग्या जाति इति उक्तं खलु, अनेक व्यक्त्यभिव्यङ्ग्या जाति इति उक्तं खलु। तस्याः जातेः शब्दरूपतयः शब्दरूप व्यक्तयः प्रकाशकाः किं भवति? ध्वनित्वेन प्रकल्पिताः, ध्वनिरूपेण प्रकल्पिताः। तत्र एवमस्ति, पश्यतु, ध्वनिः इत्युक्ते किमस्ति? तत्र एतेषाम् आशयः अस्ति जातेः शब्दरूप व्यक्तयः भवन्ति, ते ध्वनित्वेन प्रकल्पिताः। तर्हि स्फोटः इत्युक्ते जातिः स्फोटः। कीदृशजातिस्फोटः? अनेक व्यक्ति अभिव्यङ्ग्या जातिः स्फोटः। तस्य जातेः शब्दरूप प्रकाशकाः तत्र ध्वनिः तत्र ध्वनित्वेन प्रकल्पितः इति वर्तन्ते इति आशय। तत्र एवमस्ति, इति तस्य आशयः। अर्थात् तत्र स्पष्टमस्ति, तत्र किमस्ति? एकः भागः नाम जातिः स्फोटः। कीदृशी जातिः स्फोटः? अनेक व्यक्ति अभिव्यङ्ग्या जातिः स्फोटः। याः जातेः शब्दरूप व्यक्तयः ध्वनित्वेन प्रकल्पिताः। तत्र ते वस्तुतः ध्वनित्वेन अर्थात् घटपदरूप व्यञ्जक ध्वनिना घटपदरूप व्यञ्जक ध्वनिना घटजातिः अभिव्यज्यते इत्यर्थः। घटपदरूप व्यञ्जक ध्वनि तेन किम् अभिव्यज्यते? तेन घटत्वम् इति जातिः अभिव्यज्यते। घटत्वं नित्यमस्ति। किमर्थं? जाति नित्यमस्ति। तेन कारणेन शब्दः अपि नित्यः इति तेषां मतं। तावदेव अस्ति। जातिः नित्यमस्ति इति कृत्वा शब्दः नित्यः इति तेषां पक्षः। तर्हि तत्र स्फोटस्य स्पष्टता जाता। अनेक व्यक्त्यभिव्यङ्ग्या जातिः स्फोट इति स्मृताः। तदनन्तरम् अस्याः जातेः शब्दरूप व्यक्तयः ध्वनित्वेन प्रकल्पिता वर्तन्ते इति तस्य अन्वयः। एतावदेव तस्मिन् विषये वक्तव्यमस्ति। तत्र तस्य द्वितीयं मतं तद् भिन्नमस्ति। तद् वयं अग्रिमश्लोके तत् अपरं मतं तत्र प्रतिपादितमस्ति। अत्र जातिस्फोटविषये अत्र प्रतिपादितम्। जातिस्फोटः इति पक्षः अत्र उद्भवनितः। तर्हि एकवारं वयं तस्य अन्वयं पश्यामः। कश्चित् नित्यत्ववादिभिः अनेक व्यक्त्यभिव्यङ्ग्या शब्दजातिः स्फोट इति स्मृताः। कश्चित् नित्यत्ववादिभिः अनेक व्यक्त्यभिव्यङ्ग्या शब्दैः स्फोट इति स्मृताः।
अस्यां जातेः शब्दरूपव्यक्तयः ध्वनित्वेन प्रकल्पिताः वर्तन्ते इति अन्वयक्रमः। इदानीं पश्यामि अहं तत्र एतया कारिकया वयम् अत्र तिष्ठामः। इदानीं श्वः तत्र अपरस्फोटविषये प्रतिपादयामः। श्वः अपि अहं वर्गं स्वीकरिष्यामि। तत्र श्वः तदेककारिका अस्ति। तदनन्तरं पुनः 100पर्यन्तं ध्वनिकालः स्फोटै इति विवरणं। वस्तुतः प्रथम ब्रह्मकाण्डस्य हृदयभागः इदानीं चर्चमाना स्मः वयं। वस्तुतः ब्रह्मकाण्डस्य महत्त्वपूर्णभागः एषः, अत्यन्तं महत्त्वपूर्णः भागः अस्ति तत्र अग्रिमकारिकाः। एतावत्पर्यन्तं वस्तुतः तस्य पार्श्वभूमिम् उक्त्वा इदानीं स्फोटविषयं प्रति आचार्यः साक्षात् आगतवान् अस्ति। एतां कारिकाम् एकवारं पठामः। अनेकव्यक्त्यभिव्यङ्ग्या जातिस्फोट इति स्मृता कैश्चिद्व्यक्तय एवास्या ध्वनित्वेन प्रकल्पिताः। अस्तु।